सूर्य देव का सर्वश्रेष्ठ मंत्र सुनते ही आपका दुश्मन गायब हो जाएगा। बता दें कि शत्रुओं के अंदर 9 ग्रहों की कुदृष्टि समाहित होने के कारण इनके अंदर वो सभी कुविचार भरी होती है, जिन कुविचारों के कारण इन्हें एक दिन इस संसार से गायब होना पड़ता है। भक्तों, क्योंकि व्यक्ति के कुंडली में जब 9 ग्रह उत्पात मचाते हैं तो उस व्यक्ति को बर्बाद करने के लिए सबसे पहले ईर्ष्या, द्वेष और जलन जैसी भावनाएं उत्पन्न होने लगती हैं। आज मैं इन सभी 9 ग्रहों के कुप्रभावों की शांति के लिए सूर्यदेव का सर्वश्रेष्ठ मंत्र का उच्चारण पाठ करने जा रहा हूं, जिस उच्चारण पाठ को श्रवण करके कोई भी व्यक्ति अपने ऊपर चल रहे किसी भी ग्रह के कुप्रभावों और शत्रु बाधा से मुक्ति पाने के साथ साथ सभी सुखों से लाभान्वित हो सकते हैं। अगर आप कोई शत्रु द्वारा दिए गए दुखों से दुखी हैं, शत्रु आपको हमेशा प्रताड़ित करता रहता है, तो ध्यानपूर्वक इतना जरूर करें। भक्तों, मंत्र उच्चारण पाठ को सुनते समय सूर्यदेव का ध्यान करते हुए ग्रहों के कुप्रभावों और शत्रुओं से मुक्ति एवं सभी मनोकामनाओं को पूर्ण करने की विनती सूर्य भगवान से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। सूर्यदेव आपके जीवन से सभी प्रकार के शत्रुओं को गायब करके आपका जीवन खुशहाल बनाना प्रारंभ कर देंगे। भक्तों, क्योंकि सूर्य भगवान का ये बहुत ही प्रभावशाली और चमत्कारी मंत्र है, सच्ची श्रद्धा भाव से श्रवण करें। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम संकासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरं। ग्रहनक्षत्र जाः पीडास तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास्तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडाः तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाधुतिं तमोहरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। ग्रहनक्षत्रजाः पीडास् तस्कर अग्नि समुद्धवाः ताः सर्वाः प्रशमं यान्ति व्यासो वृते न संशयः। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्य भगवान पर भरोसा रखें। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।